श्रीमद् वाल्मीकि रामायणं समापन श्लोकाः स्वस्ति प्रजाप्य परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ता सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोपरहितः सज्जनाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधना सधना सन्तु जीवन्तु शरदां शतम् चरितं रघुनाथस्य शतकोटि प्रविस्तरम् एकैकम् अक्षरम् प्रोक्तम् महापातकनाशनम् शृण्वन् रामायणम् भक्त्या यः पादम् पादमेव वा यस् सयाति ब्रह्मणस्थानम् ब्रह्मणा पूज्यते सदा रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः मङ्गलं कोसलेन्द्राय महनीय गुणाब्धये चक्रवर्तितनुजाय सार्वभौमाय मङ्गलम् यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत् तत्ते भवतु मङ्गलम् यन्मङ्गलं सुपर्णस्य विनता कल्पयत् सुपुरा अमृतं प्रार्थयानस्य तत्ते भवतु मङ्गलम् अमृतोत्पादने दैत्यान् घ्नतो वज्रधरस्य तत् यत् अदितिमङ्गलम् प्रादात् यत्ते भवतु मङ्गलम् त्रीन् विक्रमान् प्रक्रमतो विष्णोरमित तेजसः यदासीन् मङ्गलम् राम तत्ते भवतु मङ्गलम् ऋतवसागरद्वीपाद् वेदालोकादिशाश्यते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा कायेन वाचा मनसेन्द्रियैव बुद्ध्यत्यात्मना वा प्रकृते स्वभावात् करोमि यत्यत् सकलं परस्मै श्रीराघवायेति समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते आत्मा त्वं क्षितिजामतिः परिजनाः प्राणा शरीरं गृहं पूजा ते विषयोपभोग रचना निद्रा समाधिस्थितिः सञ्चारः पदयो प्रदक्षिण विधिः स्तोत्राणि सर्वागिरो यद्यत् कर्म करोमि तत्तत् अखिलं रामास्तु ते पूजनम् अनेन श्रीमद् रामायण पारायणेन भगवान् सर्वदेवात्मकः सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेतः श्रीरामचन्द्रः सुप्रीतः सुप्रसन्नो वरदो भवतु। श्रीमद् वाल्मीकि रामायण पारायणं सम्पूर्णं। श्रीमद् वाल्मीकि महर्षये नमः। सर्वं श्रीरामचन्द्रार्पणमस्तु।